अस्य श्रीसूर्यसहस्रनाम स्तोत्रस्य वेदव्यास ऋषिः अनुष्टुप्छन्दः सविता देवता अभीष्टसिद्ध्यर्थे जपे विनियोगः। विश्वविद् विश्वजित्कर्ता विश्वात्मा विश्वतोमुख विश्वेश्वरो विश्वयोनिर् नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महासिद्धिर् महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तः प्रकाशकः प्राप्तयानः परप्राणः भूतात्मा प्रियतः प्रियः नयः सहस्रवात्साधुर् दिव्यकुण्डलमण्डितः अव्यङ्गधारि धीरात्मा सविता वायुवाहनः समाहितमतिर्दाता विधाता कृतमङ्गलः प्रपन्ने कल्पपातुत्रः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा हुतात्मा कृतिनाम्बरः अविचिन्त्य वपुश्रेष्ठो महायोगी महेश्वरः कान्तः कामानिरादित्यो नियतात्मा निराकुलः सप्तसप्तिरचिन्त्यात्मा महाकारुणिकोत्तमः सञ्जीवनो जीवनाथो जयो जीवो जगत्पतिः अयुक्तो विश्वनिलयः संविभागे वृषध्वजः वृषाकपिः कल्पकर्ता कल्पान्तकरणो रविः एकचक्ररथो मौनी सुरतो रथिनाम्बरः सक्रोधनो रश्मिमाली तेजो राशिर्विभावसो दिव्यकृद्दिनकृद्देवो देवदेवो दिवस्पतिः दीननाथो हरो होता दिव्यबाहुर्दिवाकरः यज्ञो यज्ञपतिः पूषा स्वर्णरेता परावरः परापरज्ञस्तरणि अंशुमाली मनोहरः प्राज्ञपतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धवहो विहितो विधिराशुगः पतङ्गः पतगस्थाणु विहङ्गो विहगो वरः हर्यश्वो हरिताश्वश्च हरितश्वो जगत्प्रियः त्र्यम्बकः सर्वदमनो भावितात्मा विषगवरः आलोककृल्लोकनाथो लोकालोकनमस्कृतः कालः कल्पान्तको वह्नि प्रपन्नः सम्प्रतापनः विलोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिमिहिरो विविधाम्बरभूषणः खगप्रकर्दनो धन्यो अयगो वाग्विशारदः श्रीमान् शिशिरो वाग्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठ श्रीधर श्रीमान् श्रीनिवासो वसुप्रदा कामचारी महामायो महोग्रो विदितामयः तीर्थक्रियावान् सुनयो विभक्तो भक्तवत्सला कीर्तिकरो नित्यं कुण्डली कवचीरथि हिरण्यरेतः सप्ताश्वः प्रयतात्मा परन्तपः बुद्धिमानमरश्रेष्ठो भोजिष्णु पाकशासनः समुद्रो धनदोधाता मान्धाता कश्मलापः तमोघ्नोध्वान्तः वह्निर्भूतान्तकरणो गुहा पशुमान् प्रियतानन्दो भूतेशः श्रीमताम्बरः नित्योदितो
नित्यरथ सुरेशः सुरपूजित अजितो विजितो जेता जङ्गमस्तावरात्मकः जीवानन्दो नित्यगामी विजेता विजयप्रद पर्जन्योऽग्निस्थितिस्थेय स्थविरोत्थनिरञ्जन प्रद्योतनोरथारूढ सर्वलोकः प्रकाशक ध्रुवो मेषी महावीर्यो हंसः संसारतारक सृष्टिकर्ता क्रिया हेतुर्मार्तण्डो मरुताम्पति मरुत्वान् गहनस्त्वष्टा भगो भर्गोर्यमा कपिः वरुणेशो जगन्नाथ कृतकृत्यः सुलोचन विवस्वान् भानुमान् कार्य कारणस्तेजसान्निधि असङ्गामि तिग्मांशु धर्मांशुर्दीप्तिदीप्ति सहस्रदीप्तिवर्ग सहस्रांशुर्दिवाकरः गभस्तिमान् दीप्तिमान् सत्त्वे मणिकुलद्युति भास्करः सुरकार्यज्ञ सर्वज्ञस्तीक्ष्णदीप्तिः सुरज्येष्ठः सुरपतिः बहुज्ञो वचसाम्पति तेजो निधिर्बृहत्तेजा बृहत्कीर्ति बृहस्पतिः अहिमानोर्जितो धीमान् नामुक्तः कीर्तिवर्धन महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रः प्रतापनस्तापि तापनो विश्वतापनः कार्तस्वरो ऋषिकेश पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहार स्थितिमान् केतुमान् नभः अनाद्यन्तोऽच्युतो विश्वो विश्वामित्रो वृणिर्विराट् अमुक्तकवचो वाग्मी कञ्चुकी विश्वभावन अनिमित्तगतिः श्रेष्ठः शरण्यः सर्वतोमुखः मृगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतुर्धर्मरतिः संहर्ता संयमो यमः प्रणतार्तिहरो वायु सिद्धकार्यो जनेश्वरः प्रभो विगाहनः सत्य सवितात्मा मनोहर हारी हरिर्हरो वायु ऋतुः कालानलच्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतः स्तोत्रम् स्तुतिहेतु प्रभाकरः सहस्रकर आयुष्मान् रोगदः सुखदः सुखी व्याधिहा सुखदः सौख्यम् कल्याणम् कलताम्बरः आरोग्यकारणम् सिद्धिर्वृद्धि बृहस्पतिः हिरण्यरेता आरोग्यम् विद्वान् रत्नो बुधो महान् प्राणवान् धृतिमान् धर्मो धर्मकर्ता रुचिप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनो द्योतः सहस्रकिरणकृति केयूरीभूषणोद्भासि भासितो भासनो नलः शरण्यार्तिहरो होता अद्योतः खगसप्तमा सर्वद्योतो भवोद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यः कल्यकरः कवि कल्याणः कृत्कल्यवपुः सर्वकल्याणभाजनम् शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मा सुनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चसामीशस्त्रैलोकेशो वशानुगः तेजस्वी सुयशाश्वर्ष्मि वर्णाध्यक्षो बलिप्रियः यशस्वी तेजोनिलयः तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगति आशुगो गतिमान् खगः गोपत्निर्ग्रहदेवेशो गोमानेकः प्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः
सर्वसाक्षी योगनित्यो नवस्वानसुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमति कृताभिख्यविशेषकः शिष्टाचार शुभाचार स्वचाराचार तत्परः मन्दारो माठरो वेणु क्षुधा पक्ष्मापतिर्गुरु सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभन महाश्वेतप्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारग क्रियावानसितो जिष्णुर्वरीयांशुर्वरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारोऽक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूषो भूष्णुर्भुवनपूजितः चक्रपाणिर्ध्वजधर सुरेशो लोकवत्सलः अग्निपतिर्महाबाहो प्रकृतिर्विकृतिर्गुणः अन्धकारः श्रेष्ठो युगावर्तो युगावित् अप्रमेयः सदा योगी निरहङ्कार ईश्वर शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चै नकारो वृत्तिदो नलः बलदो बन्धुर्मतिमान् बलिनाम्बरः अनङ्गो नागराजेन्द्र अग्नयो निर्गणेश्वर संवत्सर ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेक्षणः पद्मयोनि प्रभावानमरप्रभु सुमूर्ति सुमति सोमो गोविन्दो जगदादिजः पीतवासा कृष्णवासा दिग्वासास्त्विन्द्रियातिगः पतीन्द्रयोनेकरूपः स्कन्दः परपुरञ्जयः शक्तिमान् जलधृग्भास्वान् मोक्षहेतुर्यो निजः सर्वदर्शी जितादर्शो दुःस्वप्नाशुभनाशनः मङ्गल्यकर्ता तरणि वेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो विशाखो यजनप्रियः विश्वकर्मा महाशक्तिर्युतिरीशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्युषप्रियदर्शनः अखिन्नो वेदनिलयो वेदविदिताशय प्रभाकरोज्जितरिपुः सुजनो ऋणसारथि मुनाशी सुरतस्कन्दो महितोऽभिमतो गुरु ग्रहराजो ग्रहपतिर्ग्रहनक्षत्रमण्डलः भास्कर सततानन्दो नन्दनो नरवाहनः मङ्गल्यचारुचरितः शीर्णः सर्वव्रतो व्रती चतुर्मुख पद्ममाली भूतात्मा प्रणतार्तिः अकिञ्चन सतामीशो निर्गुणो गुणवाञ्छुचिः सम्पूर्णपुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशु क्रतुमति सर्वज्ञ सुमति सुवाक् सुवाहनो माल्यदामा कृताहारो हरिप्रियः ब्रह्मा प्रचिता प्रथिता प्रयतात्मा स्थिरात्मकः शतबिन्दु शतमुखो गरीयाननलप्रभः वीरो महत्तरो विप्र पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतितः स्थितः अनिर्देशवपु श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः स्वरथः स्वर्णो मोक्षदो बलिकेतनः निर्द्वन्द्वो द्वन्द्वः स्वर्गः सर्वगः सम्प्रकाशकः दयालु सूक्ष्मधीक्षान्ति क्षेमा क्षेमस्त
स्थितिप्रिय भूधरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचन महावराह प्रियकृत् दाता भोक्ता भयप्रद चक्रवर्ती धृतकर सम्पूर्णोऽथ महेश्वर चतुर्वेदधरो चिन्त्यो विनिन्द्यो विविधाशन विचित्ररथ एकाकी सप्तसप्तिः परापरः सर्वोदधिस्थितिकरः स्थितिस्थेयस्थितिप्रियः निष्कलः पुष्कलो विभुर्वसुमान् वासवप्रियः वसुमान् वासवस्वामी वसुधामा वसुप्रदः बलवान् ज्ञानवास्तत्त्वम् ओङ्कारस्त्रिषु संस्थितः संकल्पयो निर्जिनकृत् भगवान् कारणापः नीलकण्ठो धनाध्यक्ष चतुर्वेदप्रियं वद वषट्कारो दाता होता स्वाहाकारो हुताहुति जनार्दनो जनानन्दो नरो नारायणो बुध सन्देहनाशनो वायुर्धन्वी सुरनमस्कृतः विग्रही विमलो बिन्दुर्विशोको विमलद्युतिः द्युतिमान् द्योतनो विद्युत् विद्यावान् विदितो बलि धर्मदो हिमदो हास कृष्णवर्मा सुताजित सावित्री भावितो राजा विश्वामित्रो भृणिर्विराट् सप्ताति सप्तसुरगः सप्तलोकनमस्कृतः सम्पूर्णोऽथ जगन्नाथ सुमना शोभनप्रिय सर्वात्मा सर्वकृत्सृष्टि सप्तिमान् सप्तमी प्रिय सुमेधा मेधिको मेधो मेधावी मधुसूदन अंगिरः पतिः कालज्ञो धूमकेतुः सुकेतन सुखी सुखप्रदः सौख्य कान्तिः कान्तिप्रियो मुनिः सन्तापनः सन्तपन आतपस्तपसाम्पति उमापति सहस्रांशु प्रियकारी प्रियङ्कर प्रीतिर्विमन्युरम्भोथ अञ्जनो जगतां पतिः जगत्पिता पीतमनः सर्वः खर्वो भुवोचल सर्वभो जगदानन्दो जगन्नेतासुरादिः श्रेयश्रेयस्करो जायान् महानोत्तम उद्भव उत्तमो मेरुमेयोर्धरणो धरणीधर धराध्यक्षोद्धर्मराजो धर्माधर्मप्रवर्तक रथाध्यक्षो रथगतिस्तरुणस्तनितो नल उत्तरोऽनुत्तरस्तापि अवाक्पतिरपाम्पतिः पुण्यसङ्कीर्तन पुण्यो हेतुर्लोकत्रयाश्रय स्वर्भानुर्विगतानन्दो विशिष्टोत्कृष्टकर्मकृत् व्याधिप्रणाशनक्षेम शूरः सर्वचिताम्बरः एकरथो रथाधीश पितासनैश्चरस्य हि वैवस्वतः गुरुर्मृत्यो धर्मनित्यो महाव्रत प्रलम्बहारसञ्चारी प्रद्योतोद्योतिकानल सन्तापरत्परो मन्त्रो मन्त्रमूर्ति महाबल श्रेष्ठात्मा सुप्रियः शम्भुर्वरुतामीश्वरेश्वर संसारगतिविच्छेता संसाराणवतारक सप्तजिह्वसहस्रार्ची रत्नगर्भो पराजित कर्मकेतुर्मेयात्मा धर्माधर्मवरप्रद लोकसाक्षी लोकगुरु लोकेशष्टण्डवाहन धर्मयूपो यूपवृक्षो धनुष्पाणिर्धनुर्धर पिनाकदुं महोत्साहो महामायो महाशन वीरः शक्तिमतां श्रेष्ठ सर्वशस्त्रभृताम्बर ज्ञानगम्यो दुराराध्यो मोहिताङ्गो विवर्धन खगोन्धो धर्मदो नित्यो
चित्रविक्रम भगवानात्मवान् मन्त्र अक्षरो नीललोहित एकोनेकस्त्रैकाल सविता समितिञ्जय शारङ्गन्वानलो भीम सर्वप्रहरणायुध सुकर्मा परमेष्टि च नागपाले त्रिविस्थित वदान्यो वासुकिर्वैद्य आत्रेयोऽथ पराक्रम द्वापर परमोदार परमो ब्रह्मचर्यवान् उदिच्य वेशो मुकुटि पद्महस्तो हिमांशुकृत् स्थितः प्रसन्नवदन पद्मोदरनिभानन सायं दिवा दिव्यवपु अनिर्देशो महालय महारथो महानीश शेषः सत्वरजस्तमः कृतार्थपत्रप्रतिमो विमर्शी निर्णयस्थितः अहिंसक शुद्धमति अद्वितीयो विवर्धन सर्वदो धनदो मोक्षो विहारी बहुदायक चारुरात्रिहरो नाथो भगवान् सर्वगोव्यय मनोहर वपुशुभ्र शोभन सुप्रभावन सुप्रभाव सुप्रताप सुनेत्रो दिग्विदिक्पतिः राज्ञी प्रियः शब्दकरो ग्रहेशस्तिमिरापः सैहिकेयरिपुरदेवो वरदो वरनायकः चतुर्भुजो महायोगी योगीश्वरपतिस्तथा एतत् सर्वमाख्यातं यन्मां त्वं परिपृच्छसि नाम्नां सहस्रं सवितो पराशर्यो यदाहमे धन्यं यशस्वमायुषं दुःखदुःस्वप्ननाशनं बन्धमोक्षकरं चैव भानुर्नामानुकीर्तनात् यस्तिदं शृणुयात् नित्यं पठेद्वा प्रयतो नरः अक्षयं स्वर्गमम्बाजं भवेत् तस्योपसादितम् नृपाग्नितस्करभयं व्याधितो न भयं भवेत् विजयी च भवेत् नित्यम् आश्रयं परमाप्नुयात् कीर्तिमान् सुभगो विद्वान् स सुखी प्रियदर्शन जीवेत् वर्षशतायुश्च सर्वव्याधिविवर्जितः नाम्नां सहस्रमिदम् अंशुमतः पठेद्यः प्रातः शुचिर्नियमवान् सुसमृद्धियुक्तः दूरेण तं परिहरन्ति सदैव रोगा भूताः सुपर्णमिव सर्वमहोरगेन्द्राः इति भविष्यपुराणे सप्तमकल्पे श्रीभगवत्सूर्यस्य सहस्रनाम स्तोत्रम् सम्पूर्णम्।